श्रीगुरुवे नमः। श्री श्री चंडी प्रथमोऽध्याय। नमश्चंडिकायै मधुकैटववध। ओं क्लीं मार्कण्डेय उवाच। ओं सावर्णिः सूर्यतनयो यो मनुः कथ्यते अष्टमः। निशामय तदुत्पत्तिं विस्तरादगदतो मम। महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः। स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले। तस्य पालयतः सम्यक् प्रजाः पुत्राणि बहुरसान्। बभूवुः शत्रवो भूपः कुलाविध्वंसिनस्तथा। तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः। नुन्योरपि शतोर्यूर्ध्वे कुलाविध्वंसिभिर्जितः। ततः स पुरमायातो निजदेशाधिपोऽभवत्। आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः। अमात्योर्बलिभिर्दुष्टोर्दुर्बलस्य दुरात्मभिः। कोशबलञ्चापहृतं तत्रापि स पुरे ततः। ततो मृगयावेजेन हितस्वाम्यस भूपतिः। एकाकी हयमारुह्य जगाम गहनं वनं। स तत्राश्रममद्राक्षे द्विजवर्यैषमेधसः। प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभितं। तस्थौ कञ्चित् सकालञ्च मुनिना तेन सत्कृतः। इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे। सोऽयचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः। मत्पूर्वो इह पालितं पूर्वं मया हीनं पुरं हि तत्। मद्वृत्तोस्तैरसद्वृत्तोर्धर्मतः पाल्यते न वा। न जाने स प्रधानो मे सुरहस्ति सदा मदः। मम वैरिवशं यातः कान् भोगानुपलप्स्यते। ये ममानुगता नित्यं प्रसादधनभोजनैः। अनुवृत्तिं ध्रुवं ते यद्य कुर्वन्त्यन्न मोहे भृताम्। असम्यग् व्ययशीलोस्तैः कुर्वद्भिः सततं व्ययं। सञ्चितः सोऽयति दुःखेन क्षयं कोश गमिष्यति। एतच्चान्यच्च सततं चिन्तयामास पार्थिवः। तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः। सपृष्टस्तेन कस्तं भो हेतुश्चागमने अत्र कः। सशोक इव कस्मात्तं दुर्मना इव लक्ष्यसे। इत्याकरिणवचस्तस्य भूपतेः प्रणयोदितं। प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपं। वैश्योवाच समाधिर्नाम वैश्योऽयमुत्पन्नो धनिनां कुले। पुत्रदारुर्निरस्तश्च धनलोभादसाधुभिः। विहीनश्च धनोर्दारै पुत्रैरादाय मे धनं। वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः। सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः। किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतं। कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः। राजोवाच यर्निरस्तो भवान् लुब्धोऽयि पुत्रदारादिभिर्धनोऽयि। तेषु किं भवतः स्नेहमनुबध्नाति मानसं। वैश्योवाच एवमेतद् इथा प्राह भवानस्माद्गतं वचः। किं करोमि न बध्नाति मम निष्ठुरतां मनः। यो हि सन्त्यज्य पितृस्नेहं धनलुब्धोर्निराकृतः। पतिस्वजनहार्दं च हार्दि तेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते। यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु। तेषां कृते मे निःश्वासा दुर्मनश्च जायते।
करोमि किमियन्नमनस्ते स्वप्रीतिषु निष्ठरम्। मार्कण्डेय उवाच ततस्तो सहितो विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्यो यशौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टो कथा काश्चिच्चक्रतुर्वैश्य पार्थिवो। भगवंस्तामहं प्रष्टुमिच्छाम्येकं वदस्व तत्। राजुवाच दुःखाय यन्मे मनसः सचित्ताय ततां विना ममत्वं मम राजस्य राज्याङ्गेष्वखिलेष्वपि जानोत्वयपि यथाज्ञस्य किमेतन्मुनिषत्तम। अयं च निकृतः पुत्रो दारोर्भित्तैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दि तथा प्रति एवमेष तथाहञ्चद्दावप्यत्यन्तदुःखितो दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसो। तत्केनोतन्महाभागो यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषाः विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तुर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक्। दिवान्धा प्राणिनः केचिद्रात्राबन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजाः सत्यं किन्तु ते न हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयो। ज्ञानेऽपि सति पश्यैतान् पतगाञ्छावचञ्चुषु कर्मोक्षादितान् मोहात् पीड्यमानानपि क्षुधा। मानुषा मनुजव्यघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नम्रेते किं न पश्यसि। तथापि ममता वर्ते मोहगर्ते निपातितः महामाया प्रभावेन संसारस्थितिकारिणः। तन्नात्र विस्मयः कार्यो योगो निद्रा जगत्पतेः महामाया हरेश्चैतत्तया सम्मोह्यते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदेतच्चराचरं सैषा प्रसन्ना वरदा निरां भवति मुक्तये। सा विद्या परमा मुक्ति हेतुभूता सनातनी संसारबन्धन हेतुश्च सैव सर्वेश्वरेश्वरी। राजुवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्स्वभावाच्च सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तु ब्रह्मविदां वर। ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगो निद्रां यदा विष्णुर्जगत्ते कारणविकृते आस्तिर्यशेषमभजत्कल्पान्ते भगवान् प्रभुः। तदा द्वावसुरो घोरो विख्यातो मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतौ। स नाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रौ प्रसुप्तं च जनार्दनं तुष्टावयोगो निद्रां तामेकाग्रहृदयस्थितः। विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः। ब्रह्मोवाच तं स्वाहा तं स्वधा तं हि वषट्कारस्वरात्मिका सुधा तमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यानुच्चार्या विशेषतः। तमेव सा तं सावित्री तं देवी जननी परा तयैव धार्यते सर्वं तयै तत्सृज्यते जगत्।
तयोस्तत्पाल्यते देवी तमस्यन्ते च सर्वदा विसृष्टो सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतो यस्य जगन्मये महाविद्या महामाया महामेधा महास्मृति महामोहा च भवति महादेवी महासुरी प्रकृतिस्तञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रि महारात्रि मोहरात्रिश्च दारुणा तं श्रीस्तमीश्वरी तं ह्रीस्तं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्तं शान्ति शान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुसुंडी परिघायुधा सौम्या सौम्यतरा शेष सौम्ये वस्तति सुंदरी परा पराणं परमात्मेव परमेश्वरी यच्च किंचित् कचिद् वस्तु सद सद्बाखिलात्मिके तस्य सर्वस्य या शक्ति सा त्वं किं स्तोषेस्तदा यया त्वया जगत्स्रष्टा जगत्पाता यत्ति यो जगत् सोऽपि निद्रावशमनीतः कस्तां स्तोतुमेश्वरः विष्णुः शरीरग्रहणमहमिषान एव च कारितास्ते यतो यतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावै सोऽरुदारोर्देवी संस्तुता मोहयैतो दुराधर्षा वसुरो मधुकैटभौ प्रबोधञ्च जगत्स्वामिन्योतामच्युतो लघु बोधश्च क्रियातामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णु प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्राश्च नासिका वायुहृदयेभ्यो रसः निर्गम्य दर्शने तस्थौ ब्राह्मणो अव्यक्तजनमनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सददृशे च तु मधुकैटभौ दुरात्मानावति वीर्यपराक्रमौ क्रोधो रक्तेक्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावत्पतिबलोन्मत्तो महामाया विमोहितो उक्तवन्तो वरो असमात्तो ब्रियतामिति केशवं भगवानुवाच भवेतामुद्य मे तुष्टो मम बुद्ध्याबुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः प्रीतो स्वस्तव युद्धेन श्लाघ्यस्तं मृत्युरावयोः आवां जोहि न यत्रोर्वि सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्यादेव्यास्तु भुवः शृणु वदामि ते इति मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधः प्रथमोऽध्याय द्वितीयोऽध्याय ओं नमश्चण्डिकायै मध्यमचरित्र महिषासुरसैन्यवधः ओं अस्य श्रीमध्यमचरित्रस्य विष्णु ऋषि महालक्ष्मी देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यमचरित्रजपे विनियोगः श्रीमहालक्ष्मी ध्यानम् ओम अक्षस्राक् परशुमुगदेषु कुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसिञ्च चर्मजलजं घण्टां सुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तै प्रबालप्रभां सेवे शैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् ॐ ह्रीं ऋषिरुवाच देवासुरमभूद्युद्धं पूर्णमवदशतं पुरा महिषेऽसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरोर्महावीर्यैर्देवो सैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रो यभून् महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ
यथावृत्तं तयोस्तद्वर्णमहिषासुरचेष्टितं त्रिदोषाः कथयामासुर्देवाभिभवविस्तरं सूर्येन्द्राग्निनो नीलेन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकारान् स्वयमेवाधितिष्ठति सर्गान्निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मरिता महिषेण दुरात्मना एतद्वः कथितं सर्वममरारिविचेष्टितं शरणं च प्रपन्नाः स्मो वधस्तस्य विचिन्तताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकार कोपं शम्भुश्च भ्रुकुटिकुटिलाननौ ततो यति कोपपूर्णश्च चक्रिणो वदनात् ततः निश्चक्राम महात्तेजो ब्रह्मणः शङ्करस्य च अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतं सुमहत्तेजस्तच्चैकं समगच्छत अतीव तेजसः कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र जलव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदभुन्नारि व्याप्तलोकत्रयं तिशा यदभुच्छां भवं तेजस्तेना जायत तन्मुखं याम्येन चाभवन् केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यं चन्द्रेण चाभवत् वारुणेन च जङ्घोरुणितं वस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्यो यर्कतेजसा वसूनां च कराङ्गुल्यः कुबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयं यज्ञे तथा पावक तेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलस्य च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवं तं विलोक्य मुदं प्रापुरमरामहिषारदितः शूलं शूलाद् विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्णः समुत्पाद्य सचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुतासनः मारुतो दत्तवांश्चापं बाणपूर्णे तथे सुधि वज्रं नीन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामहिरावताद् गजात् कालदण्डादियमोदण्डं पाशञ्चाम्बुपतिर्ददौ प्रजापते साक्षमालां ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मिन् दिवाकरः कालश्च दत्तवान् खड्गं तस्याश्चर्म च निर्मलं शिरोदश्चामलमहारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद् ग्रैवेयकमनुत्तमम् अङ्गुरीयकरत्नानि समस्तासङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुञ्चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा अभेद्यं च दंशनम् अम्लानपङ्कजं मालां शिरस्सुरसि चापरम् अदजलधिस्तस्यै पङ्कजं चातिशोभनं हिमवान् वाहनं सिंहं रत्नानि विविधानि च ददाव शून्यं सुरया पाणपात्रं धनाधिपः शेषश्च सर्वनागेषु महामुनिविभूषितं नागहारं ददौ तस्मै धत्ते यः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चै साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायतायति महता प्रतिशब्दो महानभूत् चुक्षुभुः सकलालोका समुद्राश्च च कम्पिरे चचाल वसुधा चेलुः सकलाश्च महीधरा जयेति देवाश्च मुदा तमुचुः सिंहवाहिनीं तुष्टुवुर्मुनयश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धाखिलसैन्यास्ते समुत्स्थुरुदायुधाः
आह किमेतदिति क्रोधादाभ्यास्य महिषासुरः अभ्युधावत तं शब्दमशेषैरसुरोर्वितः स ददर्श तो देवीं व्याप्तलोकोत्रयां तिषा पदाक्रान्त्या नतो भुवं किरीटोल्लेखिताम्बरं शोभिताशेषपातालं धनुर्या निःशनेन तां दिशो भुज सहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं त्वया देव्यासुरोद्विषां शस्त्रास्त्रोर्बहुधा मुक्तैरादिपीतदिगन्तरं महिषासुरसेनानिश्चिक्षुराख्यो महासुरः उयुधे चामुराश्चान्यश्चतुरङ्गबलान्वितः रथानामयुतो षड्भिरुदग्राख्यो महासुरः अयुद्धतायुतानाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरशीलो महासुरः अयुतानां शतैः षड्भिर्वास्कलो उयुधेरणे गजबाजी सहस्रौ गैरनेकै परिवारितः वृतो रथानां कोट्या च युद्धे तस्मिन् युद्धत बिडालाक्षो ययुतानाञ्च पञ्चाशद्भिरथायुतै उयुधे समयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथनागहयोर्विताः उयुधे समयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रस्तु रथानां दन्तीनां तथा हयानाञ्च वृतो युद्धे तत्राभून्महिषासुरः तमरोर्भिन्दिपालश्च शक्तिभिर्मुसलैस्तथा युयुधुः समयुगे देव्या खड्गै परशुपट्टिशै क्वचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवीस्तुमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धधूतशटो देव्यावाहनकेशरी चचरासुरसैन्येषु वनेष्वि बहुतासनः निःश्वासान् मुमुषे यांश्च युध्यमानारणे अम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युयुधुस्ते परशुभिर्भिन्दिपालाशिपट्टिशै नाशयन्तो यसुरगणान् देवी शक्तुपब्रींहिता अबाधयन्तपटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतसो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन् विमोहितान् असुरान् भुवि पाशेन बद्धाचान्यान् कर्षतः केचिद्विधा कृतास्तीक्ष्णै खड्गपातोस्तथाय परे विपोथितानि पातेन गदया भुवि सेरते व्यमुश्च केचिद्रुधिरं मुसलेन भृशमहताः केचिन्निपातिता भूमौ भिन्नाः शूलेन वक्षसे निरन्तराः सरोगेन कृताः केचिद्रोणाजिरे सेनानुकारिणः प्राणान् मुमुचुस्त्रिदशारदना केषाञ्चिद्बाहवश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्तपरे पेतुरुर्व्यां महासुरा एकबाहवक्षीचरणा केचिद्देव्यदिधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिता कबन्धायुधुर्देव्या गृहीत परमायुधा न नृतुश्चापरे तत्र युद्धे तुर्यलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिष्टिपाणयः तिष्ठेति भासन्तो देवी मन्ये महासुरा पातितैरथनागाश्वैरसुरश्च वसुन्धरा अगम्यासाय भवत्तत्र यत्राभूत्संहारणः शोणितौघा महानद्यः सद्यस्तत्र विशुश्रुवः मध्ये चासुरसैन्यश्चरवारुणासुरवाजिनां क्षरेण तन्महासैन मसुराणां तथाम्बिका निन्नेक्षयं यथा वह्निश्चरति
स्त्रीनादारुमहाचं स च सिंहो महानादमुत्सृजन् धूतकेसरः शरीरेभ्योऽयमरारीनामसूनीव विचैन्नते देव्यागनुश्च तुस्तत्र कृतं युद्धं तथासुरै यथोइच्छात् तुसुर्देवः पुष्पवृष्टिमुचो दिवि इति मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुर सैन्यवधः तृतीयोऽध्याय ओं नमश्चण्डिकायै महिषासुरवधः श्रीऋषिरुवाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपादेयो यद्धुमथाम्बिकां स देवीं सरवर्षेण ववर्ष समरे असुरः यथा मेरुगिरेः शृङ्गं तयोवर्षेण तो यदा तस्य छित्त्वा ततो देवी लीलयैव सरोत्करान् जघान तुरगान बाणोर्यन्तारं चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजं चाति समुच्छ्रितं विवेध चैव गात्रेषु छिन्नधन्नानमासु गै स छिन्नधन्ना विरथो हतासो हतसारथि अभ्युधावत तं देवीं खड्गचर्मधरोऽसुरः सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजघान भुजे सव्ये देवीमप्यतिवेगवान् तस्या खड्गो भुजं प्राप्य पफाल नृपनन्दन ततो जग्राह शूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यं महासुरः जाज्ज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत तच्छूलं सतधा तेन नीतं स च महासुरः हते तस्मिन् महावीर्ये महिषस्य चमूपतौ आजगाम गजारूढश्चामरस्त्रीदशारदनः सोऽपि शक्तिमुमोच्चाथ देव्यास्तमम्बिकाद्रुतं हुङ्काराभिहतं भूमौ पातयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणस्तदपि साक्षिणत् ततः सिंह समुत्पत्य गजकुम्भान्तरस्थितः बाहुयुद्धेन युयुधे तेनोच्चैः स्त्रीदशारिणा विद्यमानो ततस्तौ तु तस्मान्नागान् महिमगतौ उयुधाते अति समरबधौ प्रहारैरतिदारुणै ततो वेगात् समुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरोश्चामरस्य पृथक् कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्टितलश्चैव करालश्च निपातितः देवी क्रुद्धा गदापात्तश्चूर्णयामास चोद्धतं बाष्कलं हिन्दीपालेन बाणस्ताम्रं तथान्धकम् उग्रास्यमुग्रवीर्यञ्च तथैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिना कायात् पातयामास वै शिरः दुर्धरं दुर्मुखञ्चोभौ सरोर्निर्णयमक्षयम् एवं संक्ष्यमाने तु ससैन्ये महिषासुरः महिषेन स्वरूपेण त्रासयामास तान् गणान् कांश्चित्तुण्डप्रहारेण खुरक्षेपैस्तथा परान् लाङ्गुलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यन् पातयामास भूतले निपात्य प्रमथानीकमभ्युधावत सोऽसुरः सिंहं हन्तुं महादेव्या कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्यं खुरक्षुन्नमहीतलः शृङ्गाभ्यां पर्वतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुन्नामहितश्च व्यसिर्यत लाङ्गुलेनाहतश्चावधी प्लावयामास सर्वतः धृतशृङ्गविभिन्नाञ्च खण्डखण्डं ययुर्घनः श्वासा नीलास्ता शतशो निपेतुर्नभसो यचला इति क्रोधसमादमातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्बोधाय ददाह करोत् सा क्षिप्ता
तस्य वै पाशं तं बबन्ध महासुरं तत्तेजोमाहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहोऽभवत् सद्यो यावत् तस्यां विकासिरः छिन्नति तावत् पुरुषः खड्गपाणिरदृश्यत तत एवासु पुरुषं देवी चिच्छेद सायकै तं खड्गचर्मणा सार्धं ततः सोऽभून् महागजः करेण च महासिंहं तञ्च कर्ष जगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषम्बपुरा स्थितः तथैव क्षोभयामास त्रैलोक्यं सचराचरं ततः क्रुद्धा जगन्माता चण्डिका पाणमुत्तमं पपो पुनश्चैव जहासारुणलोचना ननरद चासुर सोऽपि बलैर्वीर्यमुदुद्धतः विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहीतांस्तेन चूर्णयन्ति सरोत्करै उवाच तं मदोद्भूत मुखरागाकुलाक्षरं देव्युवाच गर्ज गर्ज क्षणं मूढ यावत् पिबाम्यहं मया त्वयि हते अत्रैव गर्जिष्यन्त्यासुतेवता ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढा तं महासुरं पादेनाक्रम्य कण्ठे च शूलेरैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् ततः अर्धनिष्क्रान्त एवाति देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासो युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् प्रहर्षञ्च परं जगमुः सकला देवतागणाः तुष्टुः बुस्तां सुरादेवीं सह तवो दिव्योर्महार्षिभिः जगुर्गन्धर्वपतयो न नृतुश्चाप्सरोगणा इति मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरवध तृतीयोऽध्याय। ॐ नारायणो नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव समुद्धतो जयमुखी।